ॐ श्री गणेशाय नमः। उमा भगवती येयं ब्रह्म विद्येति कीर्तिता रूपयौवन संपन्ना वधूर्भूत्वात्र सा स्थिता। नाना जाते वधूनां हे बिम्बभूता महेश्वरे। यस्याः प्रसादतः सर्वा स्वर्गं मोक्षं च गच्छते। इह लोके सुखं तद्वत् जन्तुर्देवादिकोऽपि वा। ब्रह्म विष्णुस्तथा रुद्रा शक्राद्याः सर्वदेवता। कटाक्षपाततो यस्या भवन्ति न भवन्ति च। पिनानतस्तनी प्रौढा जघना चाकृशोदरे। चन्द्राननामीन नेत्रा केशभ्रमरमण्डिता। सर्वाङ्गसुन्दरी देवे धैर्यपुञ्जविनाशिनी। काञ्चीगुणेन चित्रेण वलयाङ्गदनूपुरेः। हरिमुक्तादिसञ्जातैः कण्ठाद्याभरणैरपि। मुकुटेनापि चित्रेण कुण्डलाद्यैः सहस्रशः। विराजिता ह्यनोपम्या रूपा भूषणभूषणा। जननी सर्वजगतो द्वष्टवर्षा चिरन्तनी। तया समेतं पुरुषं तत्पतिं तद्गुणाधिकं। ब्रह्मादीनां प्रभूनां सर्वभूषणभूषितां। दिव्यचर्मावृतं सस्व दथवापि दिगम्बरं। भस्मोद्धूलित सर्वाङ्गं ब्रह्ममूर्घो घमालिनं। तथैव चन्द्रखण्डेन विराजितजटातटं। गङ्गाधरं स्मरे मुखं गोचीरधवलोज्ज्वलं। कन्दर्पकोटिसदृशं सूर्यकोटिसमप्रभं। सृष्टिस्थित्यन्तकारणं सृष्टिस्थित्यन्तवर्जितं। पूर्णेन्दुवेदेनाम्भोजं सूर्यसोमाग्निवर्चसं। सर्वाङ्गं सुन्दरं कम्बो ग्रीवं चाते मनोहरम्। आजानुबाहुपुरुषं नागयज्ञोपवेतनं। पद्मासनसमासीनं नासाग्रण्यस्तलोचनं। वामरूपं महादेवं गुरूणां प्रथमं गुरुं। स्वयज्योतिस्वरूपं तमानन्दात्ममानमद्वयं। यतो हिरण्यगर्भोऽयं विराजो जनकः पुमान्। जाता समस्तदेवानां मन्ये सा च नियामकः। नीलकण्ठमुमं देवं विश्वेशं पापनाशनं। हृदये पद्मे तथा सूर्ये वह्नौ च चन्द्रमण्डले। कैलासादिगिरौ वापे चिन्तयेद्धोगमाश्रितः। एवं चिन्तयतस्तस्य योगिनो मानसं स्थितां। यदा जातं तदा सर्वा प्रपञ्चरहितं शिवं। प्रपञ्चकरणं देवं वाङ्मनस्सगोचरं। प्रयाति स्वात्मना योगे पुरुषं दिव्यमद्भुतं। तमसः स्वात्ममोहस्य परं तेन विवर्जितं। साक्षिणं सर्वबुद्धीनां बुद्ध्यादिपरिवर्जितं। उमा सहायो भगवान् सगुणः परिकीर्तितः। निर्गुणश्च स एवायं यतो यन्योऽस्ति कांश्चन। ब्रह्मा विष्णुस्तथा रुद्रः शक्रो देवसमन्वितम्। अग्ने सूर्यस्तथाकाशः कालः सृष्ट्यादिकारणम्। एकादशेन्द्रियाण्यन्तः कारणं च चतुर्विधम्। प्राणा पञ्चमहाभूता पञ्चकेन समन्विताः। दिशश्च प्रदिशस्तद्वदुपरिष्टदधोऽपि च। स्वेदजातीनि भूतानि ब्रह्माण्डं च विराङ्वपुः। विराण्डहिरण्यगर्भश्च जीव ईश्वर एव च। माया तत्कार्यमखिलं वर्तते सदसच्च यत्।
यच्च भूतं यच्च भव्यं तत्सर्वं महेश्वरः। ॐ श्रीगणेशाय नमः। उमा भगवती येयं ब्रह्मविद्येति कीर्तिता रूपयौवनसम्पन्ना वधूर्भूत्वात्र सा स्थिता। नानाजाते वधूनां हे बिम्बभूता महेश्वरे यस्याः प्रसादतः सर्वा स्वर्गं मोक्षं च गच्छते। इह लोके सुखं तद्वत् जन्तुर्देवादिकोऽपि वा ब्रह्म विष्णुस्तथा रुद्रा शक्राद्याः सर्वदेवता कटाक्षपाततो यस्या भवन्ति न भवन्ति च पिनानतस्तनी प्रौढा जघना च कृशोदरे चन्द्राननामीन नेत्रा केशभ्रमरमण्डिता सर्वाङ्गसुन्दरी देवे धैर्यपुञ्जविनाशिने काञ्चीगुणेन चित्रेण वलयाङ्गदनूपुरेः हरिमुक्तादिसञ्जातैः कण्ठाद्याभरणैरपि मुकुटेनापि चित्रेण कुण्डलाद्यै सहस्रशः विराजिता ह्यनोपम्या रूपा भूषणभूषणा जननी सर्वजगतो द्वष्टवर्षा चिरन्तने तया समेतं पुरुषं तत्पतिं तद्गुणाधिकं ब्रह्मादीनां प्रभूनाना सर्वभूषणभूषितां दिव्यचर्मावृतं सस्व दथवापे दिगम्बरं भस्मोद्धूलित सर्वाङ्गं ब्रह्ममूर्घोघमालिनं तथैव चन्द्रखण्डेन विराजितजटातटं गङ्गाधरं स्मरे मुखं गोचीरधवलोज्ज्वलं कन्दर्पकोटिसदृशं सूर्यकोटिसमप्रभां सृष्टिस्थित्यन्तकारणं सृष्टिस्थित्यन्तवर्जितां पूर्णेन्दुवेदेनाम्भोजं सूर्यसोमाग्निवर्चसां सर्वाङ्गं सुन्दरं कम्बो ग्रीवं चाते मनोहराम् आजानुबाहुपुरुषं नागयज्ञोपवेतनं पद्मासनसमासीनं नासाग्रण्यस्तलोचनं वामरूपं महादेवं गुरूणां प्रथमं गुरुं स्वयज्योतिस्वरूपं तमानन्दात्ममानमद्वयं यतो हिरण्यगर्भोऽयं विराजो जनकः पुमान् जाता समस्तदेवानां मन्ये सा च नियामकः नीलकण्ठमुमं देवं विश्वे सम्पापनासनं हृदये पद्मे तथा सूर्ये वह्नौ च चन्द्रमण्डले कैलासादिगिरौ वापे चिन्तयेद्धोगमाश्रितः एवं चिन्तयतस्तस्य योगिनो मानसं स्थितां यदा जातं तदा सर्वा प्रपञ्चरहितं शिवं प्रपञ्चकरणं देवं वाङ्मनस्सगोचरं प्रयाति स्वात्मना योगे पुरुषं दिव्यमद्भुतं तमसः स्वात्ममोहस्य परं तेन विवर्जितं साक्षिणं सर्वबुद्धीनां बुद्ध्यादिपरिवर्जितं उमा सहायो भगवान् सगुणः परिकीर्तितः निर्गुणश्च स एवायं यतो यन्योऽस्ति कांश्चन ब्रह्मा विष्णु तथा रुद्रः शक्रो देवसमन्वितम् अग्ने सूर्यस्तथाकाशः काला सृष्ट्यादिकारणम् एकादशेन्द्रियाण्यन्तः कारणं च चतुर्विधम् प्राणा पञ्चमहाभूता पञ्चकेन समन्विताः दिशश्च प्रदिशस्तद्वदुपरिष्टदधोऽपि च स्वेदजातेनि भूतानि ब्रह्माण्डं च विराङ्वपुः विराण्डहिरण्यगर्भश्च जीव ईश्वर एव च
माया तत्कार्यमखिलं वर्तते सदसच्च यच्च भूतं यच्च भव्यं तत्सर्वं महेश्वरः। ॐ श्रीगणेशाय नमः। उमा भगवती येयं ब्रह्मविद्येति कीर्तिता रूपयौवनसम्पन्ना वधूर्भूत्वात्र सा स्थिता। नानाजाते वधूनां हे बिम्बभूता महेश्वरे यस्याः प्रसादतः सर्वः स्वर्गं मोक्षं च गच्छते। इह लोके सुखं तद्वत् जन्तुर्देवादिकोऽपि वा ब्रह्म विष्णुस्तथा रुद्रा शक्राद्याः सर्वदेवता कटाक्षपाततो यस्या भवन्ति न भवन्ति च पिनानतस्तनी प्रौढा जघना च कृशोदरे चन्द्राननामीन नेत्रा केशभ्रमरमण्डिता सर्वाङ्गसुन्दरी देवी धैर्यपुञ्जविनाशिनी काञ्ची गुणेन चित्रेण वलयाङ्गदनूपुरेः हरिमुक्तादिसञ्जातैः कण्ठाद्याभरणैरपि मुकुटेनापि चित्रेण कुण्डलाद्यै सहस्रशः विराजिता ह्यनोपम्या रूपाभूषणभूषणा जननी सर्वजगतो द्वष्टवर्षा चिरन्तनी तया समेतं पुरुषं तत्पतिं तद्गुणाधिकं ब्रह्मादीनां प्रभूनाना सर्वभूषणभूषितां दिव्यचर्मावृतं सस्व दथवापे दिगम्बरं भस्मोद्धूलित सर्वाङ्गं ब्रह्ममूर्घोघमालिनं तथैव चन्द्रखण्डेन विराजितजटातटं गङ्गाधरं स्मरे मुखं गोचीरधवलोज्ज्वलं कन्दर्पकोटिसदृशं सूर्यकोटिसमप्रभां सृष्टिस्थित्यन्तकारणं सृष्टिस्थित्यन्तवर्जितां पूर्णेन्दुवेदेनाम्भोजं सूर्यसोमाग्निवर्चसां सर्वाङ्गं सुन्दरं कम्बो ग्रीवं चाते मनोहराम् आजानुबाहुपुरुषं नागयज्ञोपवेतनं पद्मासनशमासेनं नासाग्रण्यस्तलोचनं वामरूपं महादेवं गुरूणां प्रथमं गुरुं स्वयज्योतिस्वरूपं तमानन्दात्ममानमद्वयं यतो हिरण्यगर्भोऽयं विराजो जनकः पुमान् जाता समस्तदेवानां मन्ये सा च नियामकः नीलकण्ठमुमं देवं विश्वेशं पापनाशनं हृदये पद्मे तथा सूर्ये वह्नौ च चन्द्रमण्डले कैलासादिगिरौ वापे चिन्तयेद्धोगमाश्रितः एवं चिन्तयतस्तस्य योगिनो मानसं स्थितां यदा जातं तदा सर्व प्रपञ्चरहितं शिवं प्रपञ्चकरणं देवं वाङ्मनस्सगोचरं प्रयाति स्वात्मना योगे पुरुषं दिव्यमद्भुतं तमसः स्वात्ममोहस्य परं तेन विवर्जितं साक्षिणं सर्वबुद्धीनां बुद्ध्यादिपरिवर्जितं उमा सहायो भगवान् सगुणः परिकीर्तितः निर्गुणश्च स एवायं यतो यन्योऽस्ति कांश्चन ब्रह्मा विष्णु तथा रुद्रः शक्रो देवसमन्वितम् अग्ने सूर्यस्तथाकाशः काला सृष्ट्यादिकारणम् एकादशेन्द्रियाण्यन्तः कारणं च चतुर्विधम् प्राणा पञ्चमहाभूता पञ्चकेन समन्विताः दिशश्च
प्रदिशस्तद्वा दुपरिष्टदधोऽपि च स्वेदजाते निभूतानि ब्रह्माण्डं च विराङ्वपुः विराण्डहिरण्यगर्भश्च जीव ईश्वर एव च माया तत्कार्यमखिलं वर्तते सदसच्च यत् यच्च भूतं यच्च भव्यं तत्सर्वं स महेश्वरः।